ईशानां जगतोष वेङ्कटपतेर्विष्णों परां प्रेयसीं तत्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् श्रीमन्कृपाजलनिधे कृत सर्वलोक सर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजाता श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये आनूपुरार्जितसुजातसुगन्धिपुष्पसौरभ्यसौरभगरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये सद्यो विकाशि समुदित्वरसान्द्ररागसौरभ्यनिर्भर सरोरुह साम्यवार्तां सम्यक्षु साहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये रेखामयध्वजसुधाकलशातपत्तवज्रां कुशाम्बृहकल्पकशङ्खचक्रै भव्यैरलङ्कृततलौ परतत्त्वचिह्नै श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये ताम्रोधरद्युतिपराजितपद्मरागौ बाह्यैर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नखांसुविरुधस्तशशाङ्कभासौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये।